स्वागतं करोमि। अस्माकं विद्यालये संस्कृतसप्ताह समारोहः प्रचलितः। विविधकक्षायाः छात्राः कार्यक्रमानां प्रसिद्धीकरणम् अकुर्वन्। अहं विश्वनाथः। अहं कञ्जिकोट् केन्द्रीयविद्यालयस्य प्राचार्यः अस्मि। संस्कृतसप्ताहस्य हार्दिक शुभकामनाः। जगति सर्वमानवा पाठयेम संस्कृतं। जगति सर्वमानवान् प्रापयेम भारतं सपदि परमवैभवम्। सपदि परमवैभवम् पाठयेम संस्कृतं। जगति भाषासु मधुरा मुख्या दिव्या गीर्वाणा भारती। विश्वस्य प्रसिद्धासु भाषासु संस्कृतभाषा मुख्या भवति। संस्कृतभाषा केवलं प्राचीनभाषा न, तद् संस्काराणां द्योतकं भवति। अस्माकम् आर्षभारतसंस्कृतेः अटिस्थानं भवति संस्कृतभाषा। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। अस्माकं भारतसंस्कृतिः संस्कृतभाषायां एव भवति। संस्कृते वेदाः पुराणानि उपनिषदः इत्यादयः सन्ति। तद् अतिरिच्य षड्दर्शनानि शास्त्राणि अपि उपलभ्यन्ते। प्रतिवर्षं श्रावणपूर्णिमायां संस्कृतदिनानाम् आचरणं करोति। उच्चविद्यालयेषु महाविद्यालयेषु अपि संस्कृतदिनम् अति उत्साहेन आचरणं कुर्वन्ति। संस्कृतभाषा केवलं संस्काराणां भाषा नास्ति, तत् आशयविनिमयाय अत्युत्तमा सरला भाषा भवति। सर्वे संस्कृतभाषायाः सौन्दर्यम् आस्वादयामः, तस्याः भाषायां प्रचारं च करिष्यामः। अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना, नैव क्लिष्टा न च कठिना। जयतु भारतं, जयतु संस्कृतं। धन्यवादः। पाठयेम संस्कृतं। जगति सर्वमानवान् प्रापयेम भारतं सपदि परमवैभवम्। सपदि परम। नमस्कारम्। अहम् अशोक कुमार परमार, कंजिकोड केंद्रीय विद्यालयस्य सामाजिक विज्ञान शिक्षकः अस्मि। संस्कृत सप्ताहाय मम शुभकामना। मम नाम अनीता कुमारी अस्ति। अहम् केंद्रीय विद्यालय कंजिकोडस्य संस्कृत शिक्षकः अस्मि। संस्कृत सप्ताह समारोह शुभारम्भ 19 तारीख 25 तारीख च समाप्ता इति। संस्कृत सप्ताहायोजनस्य श्रावण मासे पूर्णिमा भवति। संस्कृत दिवसः प्रारम्भ 1969 ईस्वी वर्तते। विश्वस्य उपलब्धासु भाषासु संस्कृत भाषा प्राचीनतमा भाषा अस्ति। इयं भाषा अनेकानां भाषाणां जननी मतः। अस्माभिः संस्कृतम् अवश्यमेव पठनीयं, तेन मनुष्य समाजस्य च परिष्कारः भवेत्। उक्त च अमृतं संस्कृतं मित्रः, सरसं सरलं वचः। भाषासु महनीयं यदः ज्ञान विज्ञान पोषकम्। जयतु संस्कृतं, जयतु भारतं। धन्यवादम्। आदौ कर्म प्रसंगात् कलयति कलुषं, मातृगुक्षौ स्थितं मां वेन्मूत्रमेद्य मध्ये क्वतयति नितरां। जातरो जातवेदाः यद्यद्वै तत्र दुःखं, व्यतयति नितरां शक्यते एकेन वक्तुं। क्षन्तव्यो मे पराद शिव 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 भो श्री महादेव शंभो। ओम सांद्रानंदावबोधात्मा।
नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुर्पुरुषार्धात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्त भाग्यं जनानाम् उच्चनीच जाति राज भेद भाव वारणं सामरस्य वर्धनेन शांति पूर्ण जीवन अहम् अमोल कंजीकोड केंद्रीय विद्यालय से कला शिक्षक अस्मि संस्कृत सप्ताहाय मम शुभकामना अहम् रति कंजीकोड केंद्रीय विद्यालय से आंग्ल अध्यापक अस्ति संस्कृत सप्ताह शुभकामनायाः देव मोक्षदायि दर्शनं पाठयेम संस्कृतम् सिंहं प्रतिदिनं मृगान् हत्वा आनयते एकस्मिन् दिने सः कमपि मृगं न अलभत निराशोतो भूत्वा प्रतिदिनवर्तमानः सः मार्गमध्ये एकं शृगालशावकम् अपश्यत् तं सजीवमानीय भार्याम् अवदत् प्राणाय अपि नारी ब्राणाचार्यं सन्यासीं बालं च न हन्यात् इज्ञतः वदं न करोमि सिंहस्य वचनं श्रुत्वा सिंही अवदत् प्रभो एवं चेत् अहम् इमे पालयामि इति अपि द्विपुत्रैदा सिंही शृगालशिशु स्वपुत्रमिव स्वजत्रनेय पोषयिन्दु निश्चतनोति एवं सिंहपुत्रैः साकं शृगालो अपि सुसुमघवसम् अकृत्यं नैव कर्तव्यं प्राणायोऽपि सिद्ध्यन्ति न च कृत्यं परित्याज्यं धर्म एकस्ननानतः मम नाम अमु कंजीकोड केन्द्रीय विद्यालयस्य शास्त्राध्यापिका अस्मि संस्कृतसप्ताहाय मम मङ्गलाशंसा जीवनस्य लक्ष्यमेव राष्ट्रकर्म साधना संघशक्तिवर्धनाय दिव्यभाव्ययोजना व्यक्तिरस्तु वर्तिकेति मामकीन भावना साधितास्तु माधवस्य विश्व ओणम् केरलस्य प्रमुख पर्वणि ओणम् प्रथमम् अस्ति सनातनधर्मस्य पर्वसन्नपि सर्वे केरलजनाः मा बली शासन काले देशे मानवा सर्वे समानैव आवासन सामोदमेव सर्वे आपदो नासन कदापि केषां आधयो व्याधयो नासन देशे बालमरणानि श्रोतुं नैव दुष्टजनान् द्रष्टुं नैव साध्यम् शिष्टजनैव सर्वतोऽपि कृष्णमूर्तिः श्रीकण्ठस्य मुद्रये आस्ताम् श्रीकण्ठस्य पिता समृद्धः आसीत् अतः तस्य भवने सर्वविधानि सुखसाधनानि आसन् तस्मिन् विशाले भवने चत्वारिंशत् स्तम्भाः आसन् तस्य अष्टादश प्रकोष्ठेषु पञ्चाशत् गवाक्षाः चतुश्चत्वारिंशत् द्वाराणि षड्त्रिंशत् विद्युत व्यजनानि च आसन् तत्र दश सेवकाः निरन्तरं कार्यं कुर्वन्ति परमवैभवं पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परमवैभवं सपदि परमवैभवं पाठयेम संस्कृतं